तस्य विषयः अस्ति आत्मलेखस्य कार्यतत्त्वांशः. श्रीभाष्यं विजयसारथिवर्याणां सारस्वतोत्सवः इत्यस्यां संगोष्ठ्यां वयं तेषां रचनाः अधिकृत्य पत्राणि समर्पयामः. आदौ तु कवेः विषये वयं काव्यतत्त्वानां विषये विश्लेषणं कुर्मः. तर्हि आदौ कवेः विषये वयं विवेचनं साहित्यविमर्शकग्रन्थाः रक्षणग्रन्थाः कवेः विषये किं वदन्ति. तो कवेः कारयित्री प्रतिभया समुद्भूतं कर्म भवति काव्यम्. अनन्तरं काव्यस्य प्राशस्त्यं वदति पञ्चमी साहित्यविद्या इति. सा च चतुष्णां विद्यानां निष्यङ्गरूपम् इति काव्यविमर्शकानां तत्र प्रतिभा अभिप्रतिभा. तत्र प्रतिभा का? प्रज्ञा नवनवोन्मेषशालिनी प्रतिभामता. जगन्नाथस्य मते तु प्रतिभायाः लक्षणमेवम् अस्ति काव्य घटनानुकूलशब्दार्थोपस्थितिः प्रतिभा इति. काव्यनिर्माणे अनुकूला शब्दार्थोपस्थितिः शब्दार्थयोः अनुकूलः विकासः भवति प्रतिभा इति. मम तस्य मते एवमस्ति शक्तिर्निपुणता लोकशास्त्रकाव्याद्यवेक्षणा काव्यज्ञशिक्षयाभ्यासम् इति हेतुस्तदुद्भवे इति. काव्य हेतुः एवं शक्तिः निपुणता अभ्यासः इति त्रयाणां समुदितरूपं हेतुः भवति इति मम तस्य मतम् अस्तु. तर्हि कवेः प्रतिभा कीदृशं भवति काव्यनिर्माणे कीदृशी प्रतिभा अपेक्षिता इति वयं दृष्टवन्तः. आप्तलेखः इति काव्यं पद्यकाव्यं रूपेण धरन्ति. अनन्तरम् अस्य काव्यस्य प्रक्रियां पश्यामः. अद्य प्रातः उद्घाटनसत्रे श्रीभाष्यविजयसारथिवर्याणां काव्यजीवनं जीवनकाव्यम् अधिकृत्य परिचयात्मकं लघुचित्रमेकं वयं वीक्षितवन्तः. तस्मिन् एकः विषयः विशेषतया प्रस्तुतः. सः विषयः अस्ति श्रीभाष्यविजयसारथिवर्याणां रचनाप्रक्रिया. तत्र पञ्चदशाधिकाः रचनाप्रक्रियाः प्रस्तुताः. देशभक्तिपरकाः रचनाः, सङ्गीतसाहित्यपरकाः, सूक्तसाहित्यं, सुप्रभातसाहित्यं, तेलुगुविमर्शनात्मकसाहित्यं, तत्त्वविचारात्मकसाहित्यं, प्रकेलिकाः, मालिकासाहित्यम्, उदाहरणकाव्यं, लेखासाहित्यं, गद्यं, लघुकाव्यानि, प्रान्तप्रशस्तितरकाणि इत्यादीनि. एतेषु अन्तर्भवति लेखासाहित्यम् अथवा पत्रकाव्यम्. एताः रचनाप्रक्रियाः याः अत्र उल्लिखिताः तासु बह्व्यः प्रक्रियाः आधुनिकाः सन्ति, नवीनाः सन्ति. नवीनप्रक्रियाप्रवर्तकाः सन्ति पत्रकाव्यमिति. ज्ञानपीठपुरस्कारभाक् सत्यवर्तिशास्त्रमहोदयाः अपि लिखितवान्. अतीव अङ्गुलिगणनीयाः विरलाः कवयः एव पत्रकाव्यादि प्रक्रियामनुसृत्य काव्यानि रचयन्ति. तेषु विरलेषु कविषु अन्यतमः अस्ति श्रीभाष्यविजयसारथिवर्यः. लेखासाहित्ये अथवा पत्रसाहित्ये एतेषां त्रयः रचनाः अन्तर्भवन्ति, तिस्रः रचनाः अन्तर्भवन्ति. भ्रातृलेखः, आप्तलेखः, खरं प्रति बहिरङ्गलेखः इति. भ्रातरं प्रति लेखं लिखति, आप्तं तन्नाम मित्रं प्रति लेखं लिखति, खरं प्रति अपि लिखति. तत्र व्यङ्ग्यात्मकतया देश समकालिकदेश देशकालपरिस्थितीं विवृणोति. व्यङ्ग्येन तान् तेषां विमर्शनं करोति इति विशेषः.
अस्तु आप्तलेखः इति शीर्षकं खलु तर्हि शीर्षकस्य विवेचनं कुर्मः आप्लो धातुः तं प्रत्ययः तर्हि आप्तः इति पदं सिद्ध्यति को वा आप्तः तर्कसङ्ग्रहः वदति यथार्थवक्ता आप्तः इति लेखः लिखिति धातुः तस्मात् घञ् इति प्रत्ययः विधीयते चेत् लेखः इति पदं सिद्ध्यति तर्हि आप्तलेखः आप्ताय लेखः इति वयं चतुर्थी तत्पुरुषसमासं स्वीकर्तुं शक्नुमः इति मम मतिः चतुर्थी तत्पुरुषः अस्ति इति तारभ्य चतुर्थी इति वक्तुं शक्नुमः यथा ब्राह्मणाय यवा गुः तथा अनन्तरं काव्यम् एतत् लेखासाहित्यम् इति उक्तवन्तः साहित्यशास्त्रानुसारं महाकाव्यं लघुकाव्यं कथानकं गद्यकाव्यं चम्पूकाव्यम् इत्यनेकाः अनेके प्रकाराः सन्ति एतत् काव्यं लघुकाव्यपरम्परायाम् अन्तर्भवति तत्रापि आधुनिकपरम्परा यत् पत्रलेखमस्ति पत्रसाहित्यं तस्मिन् तस्यां परम्परायाम् आप्तलेखम् अन्तर्भवति आप्तलेखः तदनन्तरम् अत्र सार्धशतं श्लोकाः सन्ति आप्तलेखे श्लोकानां संख्या सार्धशतम् अत्र आप्तः कः अस्मिन् काव्ये श्रीकाक्षां विजयसार्वल्यैः आप्तः इति तं निर्दिश्य वदति जुह्वाणि वरदरायः जुह्वाणि वरदरायः इति कश्चन श्रीभाष्यविजयसारवर्याणां वित्तं स्यात् तं प्रति एकं लेखं लिखति ज्येष्ठः वरदरायः कः करीमनगरजनपदस्य इरुकुळ्ळग्रामवासी अस्ति पद्मनायकवंशस्थः वंशजः अस्ति तर्हि जुह्वाणि वरदरायस्य वरदरायः मित्रं चेत् तस्य औन्नत्यं किम् अस्ति तर्हि वंश तस्य वंशवृत्तं जुह्वाणि वरदरायस्य वंशवृत्तं त्रयोविंशत्यां श्लोकेषु वर्णयति श्रीमान् जुह्वाणिं वंशाब्दि जुह्वाणि वंशाब्दि सुधांशो वरदाभिधः उपकर्तारमुद्दिश्य लेखोऽयं लिख्यते मया इति तं प्रति लेखं लिखते इति कविः तत्र प्रस्तौति अनन्तरम् अवशिष्टैः श्लोकैः कं विषयं प्रस्तौति समकालिकभारतराजकीयसामाजिकस्थितिगतैः संस्कृतभाषाप्राशस्त्यं साहित्य शास्त्रविषयाश्च प्रस्तौति यथावश्रुतं यथा दृष्टं वर्णयामि यथा मति लोकवृत्तं विचित्रं ते सश्रद्धमवधारय इति कविः स्ववर्णनविषयानपि सूचनात्रायेण अत्र प्रस्तौति अस्तु अत्र वर्णनविषयाः समकालिकभारतदेशसामाजिकस्थितिः राजकीयस्थितिः उक्तं खलु अस्मिन् काव्ये संस्कृतनीतिकाव्यानां प्रभावः दरीदृश्यते हितोपदेश पञ्चतन्त्र वक्तव्यसुभाषितानां रचनाशैली अत्र रचनाशैल्याः प्रभावः अत्र दृश्यते कानि नामकाकरणानि अयं विजःपरो वेति गणमालुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् इति हितोपदेशे अतीव प्रसिद्धः श्लोकः अस्ति तां शैलीम् अनुसृत्य श्रीभाष्यविजयसारथिवर्यमपि एवं लिखति पश्यन्तु अयं ममाप्तो न ममाप्तकोऽसौ इति प्रभेदो अल्पधियां प्रजायते उदारताविष्टविशिष्टमानसः विभावयत्येव जगत्कुटुम्बकं वसुधैव कुटुम्बकम् इति तत्र पदबन्धः अस्ति अतः जगत्कुटुम्बकम् इति वदति तथैव परोपकाराय फलन्ति वृक्षः वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकारार्थमिदं शरीरम् एतस्य श्लोकस्य शैलीमनुसृत्य लिखति कविः
अर्थः अनन्तरं रसः इत्यादि नीति काव्ये प्रायः नायकः न भवति अत्र नास्ति रसः अपि गोवारसः नीति उपदेशात्मक विवेचनं किं वदति सः उपदेशविषयान् उपदेशप्रधानेषु कुर्यात् सर्वेषु अनुष्ठितम् एतदनुसृत्य श्रीभाष्यवेदसारिवर्यः अधिकतया अनुष्ठानं प्रयत्तम् तर्हि एकं श्लोकं प्रस्तौमि ध्येयं वा यदि वा पद्यं ग्राफिकं व्यावहारिकं स्पन्दस्य नवीनाशक्तिं साहित्यपदभाग् भवेत् इति तथैव अतीव विरलानि वृत्तानि अपि प्रयुक्तानि मध्ये भविक्रीडितं चातुर्यक्रीडितं वसन्ततिलक इति एकं श्लोकं शाकुलविक्रीडनगुण्ठितं श्लोकं प्रस्तौमि